सुरेश शरणं शर्मा संवत्सरो यानवतरे सर्वदर्शनः अज सर्वेश्वर सिद्धरादिरज्जुलः वृषाकपिरमेयात्मा सर्वयोग विनुसृतः वसुर्वसुमः सत्यः नमः अमो महमुरलीकाक्षो जगन्नाथाकृतिः रुद्रो बहुशिरा बभ्रो वयोश्रवः अमृतः शतधानुवरारो महातपः सर्वविद्वानो विश्वदेवो जनार्दनः वेदो वेदविदव्यो वेदांगो वेदविष्टविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष पुराणः चतुरात्मा चतुर्व्यूह चतुर्ब्रह्म चतुर्भुजः वाहिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुः अमोघसुचिरोजितः अतीन्द्र संग्रह सद्गो कृतात्मा यमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महत्साहु महाबलः महाभूतिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपु श्रीमान् अमेयात्मा महात्रिधः महेश्वासो महीभक्ता श्रीनिवास सदाङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविन्दापतिः मरीकृष्ण मनोहंसः